If Breathless by Shankar Mahadevan was in Sanskrit. को हि तु मिलितुमय प्रतीयते यथा मम सकल जीवितमिव गीतानां ऋतुवर्णानां वर्षा सुगन्धानाम् उन्मादकमिह सर्वमपि भाति मन्दारकमिह सर्वमपि लसति गुप्तनिहिताश्च सर्वदिशा इव परिवर्तिताश्च सकलाशा इव जागृत स्वप्नं हृदयस्पन्दनं श्वासे विकम्पनमधरे सुगायनं नयनो स्वप्नं स्वप्नेऽतीतं सुमधुरस्मरणं यदा कुपि आयान् ममैव छायावद्हृदय निवासः कथमपि वर्ण्यः प्राप्तः कथमिति यत्प्रियवदने विकीर्णालक प्रतिभाति यथा भृङ्गान्तरितं तुषारतिमितं विकसित कुसुमं मेघानां मध्ये गुप्तश्चन्द्रश्चरति यथा रात्रिजवनिकायां प्रभातोऽस्ति रश्मिः रश्मिः नयनो स्वप्नः सागरो यत्र प्रेम्णः ताराच्छादनमिव परिदृश्यते कोऽपि वारितरङ्गवद्भाषते यथा मणिवर्षा इव यथा क्वयामिनि नूपुरगुञ्जति यथा क्वयि सरकक्षारः पतति खण्डयति इव यथा विपञ्चिं वादयति कोऽपि यथा पूर्णिमायां गायति कोऽपि यथा कोऽपि मन्दम् आह्वयति।